व्याख्या मुद्रां करसरसिजैः पुस्तकं शङ्खचक्रे बिभ्रद्भिन्नस्फुटिगृचिरे पुण्डरीके निषण्णः अम्लानः श्रीरमृतवृषदैरंशुप्लावयन्माम् आविर्भूयाद्दनघमहिमा मानसे वागधीशः। कृष्णाय वासुदेवाय हरये परमात्मने प्रणतक्लेशनाशाय गोविन्दाय नमो नमः। एतस्मिन् संस्कृतशौर्यम् इति पटले सम्बद्धाः समेऽपि विद्वांसः समेऽपि छात्राः सर्वे जिज्ञासवः सहृदयाः अपि च एतस्य पटलस्य संस्कृतशौर्यम् इत्याख्यस्य संस्थापकः संचालकः राजकुमारश्च समेषाम् एतस्मिन् महाभाष्य व्याख्याने स्वागतम्। यस्तरे रक्षोः गमलघ्व संदेहः प्रयोजनम् इति व्याख्यानावसरे तत्र रक्षा विषये ऊहः इति विषये च व्याख्यानं जातमासीत्। तत्र ऊहः कीदृशः करणीयः इति विषयेपि विवेचनं जातम्। अथ च ऊहितमन्त्रेषु तत्र मन्त्रत्वं वेदत्वं तिष्ठति न वा इत्यस्य विचारः सञ्जातः। कैयटेन सम्यक्तया तत्र उपस्थापितं, नागेशभट्टेन च सम्यक्तया तस्य प्रदीपस्य व्याख्यानं विहितम्। अत्र यल्लिखितं वर्तते न सर्वैर्लिङ्गैर्न च सर्वाभिर्विभक्तिभिर्वेदे मन्त्राः निगदिताः। अत्र लिङ्गानां कथनं वर्तते, विभक्तीनां कथनं वर्तते, किन्तु प्रकृतेः कथनं नास्ति। तर्हि प्रकृतिज्ञानं कथं स्यात्? प्रकृतिं यदा लिङ्गस्य विभक्तीनां वा तत्र स्थितिः न भवितुमर्हति इति कृत्वा नागेशभट्टः तत्रैव प्रतिपादयति लिङ्गपदं प्रकृत्यादेव रूपलक्षणम्। अर्थात् लिङ्ग इत्यनेन लिङ्गविशिष्ट प्रकृतेरपि ग्रहणं भवति। अतः केवलं लिङ्गशब्दः केवलं लिङ्गस्य बोधकः नास्ति, अपि तु तत्र प्रकृतीनामपि बोधकं वर्तते। अतएव यत्र ऊहाकरणं भवति तत्र प्रत्यय ऊहाकरणं प्रकृति ऊहाकरणम् एवमेव तत्र लिङ्गस्यापि ऊहा भवति, प्रत्ययस्यापि ऊहा भवति। अयं यः ऊहः अत्र दर्शितः वर्तते प्रदीपग्रन्थे शौर्यं चरुं निर्वपेत् ब्रह्मवर्चस्कामः इति निर्देशानुसारेण सूर्यायत्वा जुष्टा निर्वपामि इति तत्र प्रकृति ऊहः वर्तते। लिङ्गस्यापि ऊहा कथिता वर्तते। तत्रैव यथा देवी रासः शुद्धः स्थेयत्यप्सु विनियुक्तो मन्त्रः, तत्र प्रकृतिमन्त्रः वर्तते। देवी रासः शुद्धाः आपः इति रूपेण तत्र मन्त्रः कश्चन आगतः वर्तते। अत्र अप् शब्दः नित्यस्त्रीलिङ्गः, अतः तत्र देवीः आपः शुद्धाः इत्यरूपेण तत्र कथितमस्ति। यदा आज्यविषये काचन ऊहा कर्तुं शक्यते तत्र आज्यशब्दः नपुंसकलिङ्गः, तर्हि तत्र देवाज्यं शुद्धमसीति एव रूपेण तत्र ऊहा क्रियते। एवं प्रत्यय ऊहा अपि भवति। प्रत्यय मात्र से यथा मा भेर्मा संविक्था
इति पूर्वडाशे अवदानमन्त्रः अत्र थानासु ऊहः तत्र मा वैष्ट मा संविज्जिफम् एवं रूपेण अत्र बहुवचने स्वरूपं भवति पूर्वम् एकवचनस्य स्वरूपम् आसीत् याज्ञिकाः संविजित्वम् इत्यूहं कुर्वन्ति एवं रूपेण तत्र ऊह विषये तत्र सर्वत्र कथितं वर्तते। अनन्तरं तत्र आगमः खल्वपि इति प्रयोजनम् अत्र दत्तं वर्तते। वस्तुतः इदं प्रयोजनं नास्ति, अपितु प्रयोजकः भवति। अत्र भाष्यकारः कथयति ब्राह्मणेन निष्कारणो धर्मः षडंगो वेदो ध्येयो ज्ञेयश्चेति। तत्र अत्र ब्राह्मणेन इति कथितं न तु द्विजेन इति कथितं। कथं? कारणं किमस्ति तस्य? तत्र कारणमित्थमस्ति यत् अन्येषां तत्कर्म भिन्नं भिन्नं भवति। ब्राह्मणस्य मुख्यं कार्यं किं वर्तते? तत्र वेदाध्ययनं वेदाध्यापनं वेदाद्यध्ययनं वेदाद्यध्यापनं अनन्तरं याज्ञविधानं तत्र स्वयमेव यज्ञकर्मविधानं अन्येषां तत्र यजमानानां यज्ञकार्यविधानं तो एवं तत्र दानग्रहणं दानकरणं वेदाध्ययनं वेदाध्यापनं यागकरणं याग विधायकत्वम् एवं तत्र षट् कर्माणि ब्राह्मणानां वर्तन्ते। तत्र वेदानां वेदांगानां शास्त्राणां यदा अध्ययनं न भवति चेत् तर्हि एतेषां कर्मणां विधानं न भवितुं शक्यते सम्यक्तया। अत एव चेत् किमपि प्रयोजनं न सिद्ध्यति तदा प्रवृत्तिर्न स्यात्। अस्मात् हेतोः केवलं ज्ञानमेव प्रयोजनम् इति मत्वा ब्राह्मणे निष्कारणो धर्मः षडंगो वेदो ध्येयः ज्ञेयः इति तत्र लिखितं वर्तते। तर्हि प्रधानं च षट्सु अंगेषु व्याकरणं। सर्वेषु वेदांगेषु प्रधानं व्याकरणं भवति। प्रधाने कृतो यत्नः फलवान् भवति। प्रधाने व्याकरणे कृतः यत्नः सम्यक् कृतः अध्ययनं तत्र फलवान् भवति। अर्थात् व्याकरणस्य सम्यक् अध्ययनेन समेषामपि वेदांगानां सम्यक् ज्ञानं भवितुमर्हति इत्यर्थः। न केवलं वेदांगानाम् अपितु समेषामपि शास्त्राणां तत्र तथा ज्ञानं भवति। अथ च वेदानामपि यदा तेषाम् अर्थज्ञानाय प्रयत्नः क्रियते तदापि व्याकरणशास्त्रं सम्यक्तया उपयोगी भवति। एतयोः तत्र तथा प्रतिपादितं वर्तते। अत्र वेदांगानि सन्ति व्याकरण शिक्षा विकल्प व्याकरण निरुक्त ज्योतिष प्रभृतीनि। तत्र तेषाम् अध्ययनं करणीयम्। अध्ययन पदार्थः कः? गुरुमुखोच्चारण पश्चात् तथैव उच्चारण पूर्वकम् अध्ययनमेव तत्र अध्ययन पदार्थः। ज्ञेयः इत्यस्य सम्यगर्थ बोध पर्यन्तम् अध्ययनं करणीयम् इत्यर्थः। ब्राह्मणस्य विकथनम् इतर पूर्वं कथितम् अस्माभिः। तथापि ब्राह्मणस्य सर्ववर्ण गुरुत्वात् परमार्थतत्त्वचिन्तकत्वात् तेषां दृष्टकारणम् अपेक्ष्य अध्ययनं महत्वसूचकं वर्तते। यतोहि सम्पूर्णस्य जगतः अध्यापनस्य भारः ब्राह्मणेषु भवति इति पूर्वमासीत्। साम्प्रतं तथा नास्ति। साम्प्रतं तु
समेषां तत्र अध्यापन विषय प्रवृत्ति दृश्यते, तथापि अद्यापि वेदांगानाम् अध्ययने आधिक्येन तत्र ब्राह्मणानां प्रवृत्ति दृश्यते। तो एवं व्याकरणस्य अध्ययनं सर्वथा सर्वशास्त्र उपकारकत्वात् उपयोगी वर्तते। अतएव लिखितं वर्तते पदमञ्जर्याम्, उपासनीयं यत्नेन शास्त्रं व्याकरणं महत् प्रदीपभूतं सर्वासां विद्यानां पदमास्थितम्। व्याकरणशास्त्रं समेषामपि शास्त्राणां परिज्ञानाय प्रदीपभूतं वर्तते। अतः प्रदीपभूतस्य एतस्य व्याकरणस्य अध्ययनाय तथा प्रयत्नः करणीयः भवति। वाक्यपदीय ग्रन्थेऽपि एतस्य व्याकरणस्य विषये तत्र बहु प्रतिपादितं वर्तते व्याकरणस्य महत्त्वं। तत्र इदं व्याकरणशास्त्रं तत्र मोक्षस्यापि कारणं भवति तथा प्रतिपादयति। यतोहि ते भर्तृहरिमहोदयाः तत्र शब्दज्ञानं शब्दब्रह्म इति मत्वा तत्र व्याकरणस्य तत्र ज्ञानेन मोक्षं मन्यन्ते ते। इदमाद्यं पदस्थानं सिद्धिसोपानकर्मणाम् इयं सा मोक्षमाणानाम् अजिह्वाराज्य पद्धति एव रूपेण तत्र प्रतिपादितमतैः। इत्थम् एतद् व्याकरणशास्त्रम् अध्येतव्यं विशेषतः ब्राह्मणैः सामान्येन सर्वैरपि। यतोहि येषां तत्र अध्यापनवृत्तिर्नास्ति, अन्या वा वृत्तिर्वर्तते, तेषामपि शब्दपरिज्ञानाय साधुशब्दज्ञानाय व्याकरणस्य अध्ययनम् आवश्यकम् इति कृत्वा एतस्मिन् विषये आगमः यः वर्तते सः तत्र प्रयोजकः भवति, प्रयोजनं नास्ति। अतएव अत्र प्रदीपकारः कथयति, आगमः प्रयोजनः प्रवर्तकः नित्यकर्मतां व्याकरणध्यानस्य दर्शयति। अत्र फल प्रयोजन शब्देन फल प्रयोजकश्चोच्यते इति तत्र लिखति। निष्कारणम् इति शब्दस्य व्याख्यानं कैयटः विदधाति, दृष्टं कारणम् अनपेक्ष इत्यर्थः। अर्थात् शास्त्राध्ययनेन व्याकरण वेदांगाध्ययनेन तत्र अदृष्टम् उत्पद्यते। तो अदृष्टं कारणं तु भवति तर्हि तत्र निष्कारणत्वं कथम् आगतम्? निष्कारणत्वं तु भवत्येव नहि। तदा उच्यते दृष्टकारणम् अनपेक्ष। अदृष्टकारणं भवतु न, किन्तु दृष्टकारणं न। दृष्टकारणं किं? द्रव्यादि प्राप्तिः, ऐश्वर्य प्राप्तिः। तत्सर्वम् अनपेक्ष एव तत्र वेदांगादि अध्ययनानां तत्र व्याकरणस्य अध्ययने प्रवृत्तिर्भवति सर्वेषाम् इति तत्र तात्पर्यम्। तो इत्थम् अयं विचारः सम्पन्नः। अग्रे तत्र अन्यः विषयः वर्तते, लघ्वर्थं चाध्येयं व्याकरणम्। एतस्मिन् विषये भाष्यकारः कथयति, ब्राह्मणेन अवश्यं शब्दाः ज्ञेयाः, न चान्तरेण व्याकरणं लघुनोपायेन शब्दाः शक्याः विज्ञातुम् इत्यध्येयं व्याकरणम्। अर्थात् शब्दाः कथं ज्ञेयाः, शब्दानां ज्ञानं कथं स्यात्? तत्र भाष्यकारः कथयति, शब्दानां ज्ञानं यद्यपि सर्वैः करणीयं, तथा विशेषतः ब्राह्मणैः करणीयम्।
तो शब्दानां तत्र ज्ञानं कथं स्यात्? यतो हि शब्दाः तत्र भूयांसः सन्ति, समेषां ज्ञानं प्रतिपदपाठेन न भवितुमर्हति इति कृत्वा व्याकरणद्वारा यदा शब्दानाम् अध्ययनं क्रियते तदा लघुना उपायेन तत्कर्तुं शक्यते। अतः भगवान् भाष्यकारः कथयति न च अन्तरेण व्याकरणं लघुना उपायेन शब्दाः शक्याः विज्ञाते। तो लघुना उपायेन शब्दानां ज्ञानं करणाय व्याकरणस्य अध्ययनं करणीयम्। कैयटः कथयति ब्राह्मणेन इत्येव कथनं कथं वर्तते? अत्रापि प्रश्नः समादधाति च अध्यापनं ब्राह्मणस्य वृत्तिः न च अशब्दज्ञं तम उपश्लिष्यन्ते शिष्याः। यः सम्यक्तया शब्दज्ञानं न कृतवान् तर्हि ये शिष्याः सन्ति, छात्राः सन्ति, तस्य पार्श्वे अध्ययने नागमिष्यन्ति। यदि शब्दज्ञानमेव तस्य नास्ति। तो यः सम्यक्तया शब्दानां ज्ञानं कारयितुं समर्थः भवति स एव अध्यापनं कर्तुं शक्नोति। यः शब्दानां ज्ञानं कारयितुं सक्षमः नास्ति, समर्थः नास्ति, सः अध्यापनं कर्तुं नैव अर्हति। अध्यापनं च ब्राह्मणस्य वृत्तिः, अध्यापनं विना तस्य वृत्तिरेव न स्यात्। अतएव तत्र शब्दज्ञानं तस्य कृते तत्र आधिक्येन आवश्यकं वर्तते। और सामान्यतया समेषां कृते शब्दज्ञानम् आवश्यकं भवति। तत्र शब्दज्ञानाय लघुः उपायः व्याकरणम् एव वर्तते, अन्यत् किमपि नास्ति इति कृत्वा अत्र लघ्वर्थं चाध्ययं व्याकरणम् इति भाष्यकारः सम्यक्तया प्रतिपादितवान्। अनन्तरं प्रयोजनं वर्तते असन्देहार्थं चाध्येयं व्याकरणम्। असन्देहस्य निवृत्तये व्याकरणस्य अध्ययनम् आवश्यकं भवति। यतो हि शब्द परिज्ञाने पदे पदे सन्देहः भवति, अयं साधु शब्दः वा असाधु शब्दो वा। तो एवं रूपेण शब्दानाम् असन्दिग्धं ज्ञानं स्यात्, एतदर्थं व्याकरणस्य अध्ययनम् आवश्यकं वर्तते। तो अत्र असन्देह विषयेपि काचन जिज्ञासा भवति। असन्देह पदार्थः कः? अत्र संदेहस्य प्रागभावः, संदेहस्य प्रध्वंसाभावो वा। अत्र किं वर्तते? तदा कैयटः समादधाति अत्र उभयत्रं वर्तते। संदेहस्य प्रागभावः अपि वर्तते, प्रध्वंसः भावः वर्तते। तो संदेहस्य प्रागभावः कुत्र? संदेहस्य प्रागभावः वैयाकरणानां। यावत् वैयाकरणत्वं नास्ति तावत् संदेहः। वैयाकरणत्वे सति संदेहः भावः, अर्थात् संदेहस्य प्रागभावः। वैयाकरणत्वं नाम व्याकरणं वेत्ति अधीते वा वैयाकरणः इति तत्र व्युत्पत्ति व्याकरण वैयाकरण शब्दस्य वर्तते। तो यः व्याकरणं सम्यक् वेत्ति तर्हि अयं शब्दः साधु असाधु वा एवं रूपेण सन्देहः स्यादेव नहीं। यावद् व्याकरणं नाधीतवान् तावदेव सन्देहः। अतः सन्देहस्य तत्र प्रागभावः। ये व्याकरणं नैव जानन्ति तेषां तत्र सन्देहः पूर्वमेव उत्पद्यते।
अनन्तरं तस्य व्याकरणस्य ज्ञाने सति तस्य ध्वंसः भवति इति कृत्वा प्रध्वंसाभावः। अतएव अत्र कैयटः कथयति न हि वैयाकरणसंशयः उत्पद्य विनश्यति इतरस्यैव तदुपादानात्। इतरस्यैव अर्थात् अवैयाकरणस्यैव तदुत्पादात् अर्थात् सन्देहस्य तत्र सन्देहस्य स्थितिः भवति, अनन्तरं सन्देहस्य प्रध्वंसाभावः भवति। इत्थं तत्र असन्देहः पदार्थः द्विविधः। वैयाकरणानां कृते तत्र प्रागभावरूपः, अन्येषां कृते प्रध्वंसाभावरूपः इति कैयटेन प्रतिपादितम्। नागेशभट्टः अपि कथयति सन्देहभावः स च न अत्यन्ताभावः तस्य नित्यत्वात्। यतो हि अत्यन्ताभावः नित्यः भवति, अथ च यः प्रागभावः यश्च प्रध्वंसाभावः सः अनित्यः भवति। अस्माद्धेतोः अत्र प्रध्वंसाभावः प्रागभावः अनयोः कः स्यात्? तत्रापि नागेशभट्टः कहते न च ध्वंसः तद्विषयक वैयाकरण ज्ञानवतः संदेहस्यैव अभावेन तत् असंभवात्। अर्थात् ध्वंसाभावः वैयाकरणानां कृते भव न भवति। यावद् व्याकरणं ज्ञानं नास्ति तावदेव सन्देहः। सति व्याकरणज्ञाने सन्देहाभावः, अस्माद्धेतोः तत्र सन्देहस्य प्रागभावः एव भवति तेषां तत्र मते। यस्य तु अधीत व्याकरणस्यापि क्वचित् सन्देहः सः तद्विषयक वैयाकरणत्वाभावान् भाववान् एव। नागेशभट्टः कथयति यथा कश्चन व्याकरणस्य अध्ययनं कृतवान् अर्थात् तथापि क्वचित् सन्देहः उत्पद्यते तर्हि तस्य वैयाकरणत्वमपि वर्तते, सन्देहोऽपि वर्तते। तर्हि कथं भवतः कथनं वर्तते वैयाकरणेषु तत्र सन्देहस्य प्रागभावः एव भवति, प्रध्वंसाभावः न भवति इति। तदा समादधाति स तद्विषयक वैयाकरणत्व अभावान्। अर्थात् यस्मिन् विषये सन्देहः तन्निरूपित वैयाकरणत्वं तस्मिन् विरक्ति विशेषे नास्ति इति कृत्वा तत्र सन्देहः तादृशः भवति। एवं तेषां समाधानं वर्तते। अतएव नागेशभट्टोऽपि प्रागभावस्यैव समर्थनं करोति, प्रध्वंसाभावस्यापि समर्थनं कुत्रापि न करोति इति तस्य मतं वर्तते। अधुना तत्र उदाहरणं भगवान् भाष्यकारः प्रयच्छति कथं भूतः सन्देहः उत्पद्यते, समाधानं च कथं भवति इति एवं रूपेण। यथा तत्र स्थूल प्रसतीम् अग्निवारुणीम् अनड्वाहीम् आलभेत् इति वाक्यं वर्तते। स्थूल प्रसतीम् अग्निवारुणीम् अनुड्वाहीम् आलभेत्। अत्र स्थूल प्रसति इति शब्दः समस्त शब्दः वर्तते। तत्र प्रश्नः भवति अत्र कः समासः? स्थूला चासु प्रसति च एवं रूपेण कर्मधारः समासः, अथवा स्थूला पृषति यस्याः सा स्थूल पृषति एवं रूपेण तत्र बहुव्रीहि समासः। कीदृशः समासः वर्तते इति तत्र सन्देहः भवति। यश्च वैयाकरणः सः तत्र समाधानं कर्तुमर्हति, किन्तु यः अवैयाकरणः सः सम्यक्तया समाधानं न कर्तुं पारयति। अतएव भगवान् भाष्यकारः लिखति तस्यां सन्देहः स्थूला चासौ प्रसृति च स्थूलानि वा प्रसन्ति यस्याः सा स्थूल प्रसृति एवं रूपेण तत्र सन्देहः दत्तः। तो तां न अवैयाकरणः स्वरतः अध्यवस्यति। यः अवैयाकरणः सः स्वरमाध्यमेन तत्र समासस्य निर्णयं न कर्तुं शक्नोति, किन्तु यः वैयाकरणः सः स्वरेण तस्य समाधानं कर्तुं शक्नोति। यतो हि यत्र कर्मधारय समासस्तु तत्र तत्पुरुष इत्यधिकारस्य अधिकारे सत्वात् तत्र तत्पुरुष संज्ञकः एव भवति। फलतः अत्र यदा स्थूल पृष्ठति इत्यत्र ती घटकः ईकारः
उदात्तः भवति तदा अत्र कर्मधारय समासः इति निर्णीयते। चेत् अत्र स्थूल पृषति इत्यत्र ति घटकः अकारः उदात्तः नास्ति, अपि तु स्थूल इत्यत्र लकार घटकः अकारः उदात्तः वर्तते, तर्हि अत्र बहुव्रीहि समासः। यतोहि बहुव्रीहौ प्रकृत्या पूर्वपदम् इति सूत्रेण पूर्वपदम् उदात्तं भवति बहुव्रीहि समासः। तो तत्र पूर्वपदमस्य स्थूला प्रस्थित स्थूल शब्दः वर्तते। स्थूल शब्दस्य लकार घटकः अकारः उदात्तः भवति, अन्तोदात्तः स्थूल शब्दः वर्तते। अस्मात् हेतोः बहुव्रीहि समासे स्थूलत्यत्र लकार घटकः अकारः उदात्तः भविष्यति, अन्ये सर्वे अनुदात्तं पदमेकवर्जम् इति सूत्रेण अनुदात्तः भवन्ति इति कृत्वा अत्र स्थूल प्रस्थित शब्दः मध्योदात्तः भवति बहुव्रीहि समासे स्वीकार्य। अत्र यः किं स्वरूपम् अत्र आगच्छति समास विषये, यदा तत्र स्थूला चासु पृषति इति कर्मधारय पक्षे पृषति शब्देन पृषत्ववती, तो पृषत्वती इत्यस्य तात्पर्यं बिन्दुमती गौरेव अभिधीयते। स्थूला चापि सा बिन्दुमती स्यात्, स्थूला च स्यात् गौ इति तस्य तात्पर्यं भवति। किन्तु बिन्दूनां स्थौल्यं पृषत्सु एव भवति। गौस्तु स्थूला वा भवति कृशा वा भवति इति तत्र विचारः न भवति। यदा तत्र लकाराकारे उदात्तत्वं भवति तदा पूर्वप्रकृतिस्वरः, तदा बहुव्रीहि समासः क्रियते। निश्चयेन अत्र न वक्तुं शक्यते अवैयाकरणैः अत्र कर्मधारय समासो वा बहुव्रीहि समासो वा, एतस्य निर्णयः कथं स्यात्। तो यावत् वेदाध्ययन यावत् व्याकरणस्य अध्ययनं नास्ति तावत् स्वरस्यापि ज्ञानो न भवति। अतएव सन्देहः भवति। व्याकरणज्ञाने सति अत्र कर्मधारय समासः अत्र बहुव्रीहि समासः वा, एतस्य निर्णयः स्वरं दृष्ट्वैव क्रियते। अतएव अत्र असन्देहः भवति वैयाकरणस्य। तत्र असन्देहः इत्यस्य तात्पर्यं कथितम् अस्माभिः यदि तत्र प्रागभावरूपः एव न तु प्रध्वंसाभावरूपः इति तत्र समाधानं दत्तं वर्तते। अत्र किमस्ति, कः स्वरः इति स्वीकारे अत्र वस्तुतः अत्र बहुव्रीहि समासः एव स्वीक्रियते। तत्र लकार घटकस्य अकारस्य उदात्तत्वात् तस्य निर्णयः भवति। तो अतएव अत्र अयं विचारः भाष्यकारेण अत्र उपस्थापितः यत् समस्त शब्दानां ज्ञानाय तेषां विषये तत्र व्याकरणस्य ज्ञानमपि आवश्यकं भवति, अन्यथा एवं भूतेषु अस्थिरैः सन्देहः स्यात्। तादृशस्य सन्देहस्य तत्र निवृत्तिः व्याकरणाध्ययनं विना न भवितुमर्हेत् इति कृत्वा व्याकरणस्य अध्ययनं करणीयम्। इत्थं भगवान् भाष्यकारः एतानि रक्षादीनि प्रयोजनानि कथितवान्, येन तस्य सर्वेषां तत्र व्याकरण प्रवृत्ति विषये ज्ञानं भवति। यथा पूर्वमेव अस्माभिः उक्तम् आसीत्, यावत् प्रयोजन ज्ञानं न भवति तावत् प्रवृत्तिर्न भवति। यतोहि प्रवृत्तिं प्रति कृतसाध्यत्व प्रकारं ज्ञानम् अथ च इष्ट साधनत्व प्रकारकं ज्ञानं बलवद अनुष्ठान अनुबन्धित्व प्रकारकं ज्ञानम् आवश्यकं भवति। प्रयोजन ज्ञानेन तेषां समेषां ज्ञानं भवति इति कृत्वा प्रयोजनम् अत्र उपात्तं वर्तते। एतानि शब्दानुशासनस्य प्रयोजनानि इति पूर्वमेव भगवान् भाष्यकारः प्रतिपादितवान्। अधुना भगवान् भाष्यकारः पुनः अपि कथयति, इमानि च भूयः शब्दानुशासन प्रयोजनानि। भूयः यद्यपि रक्षादीनि प्रयोजनानि कथितानि सन्ति, पुनरपि एतानि प्रयोजनानि कथ्यन्ते शब्दानुशासनस्यैव। तानि कथं भूतानि?
प्रयोजन प्रयोजनानि इति तत्र कथ्यन्ते। या तत्र मुख्यं प्रयोजनं तत्र शब्दानुशासनं, साक्षात् प्रयोजनं व्याकरणशास्त्रस्य। रक्षादीनि प्रयोजन प्रयोजनानि अर्थात् शब्दानुशासनस्य प्रयोजनानि। एतानि यानि प्रयोजनानि साम्प्रतं तत्र उच्यन्ते भाष्यकारैः, इमानि च भूयः शब्दानुशासन प्रयोजनानि, तत्र एतानि आनुषंगिक प्रयोजनानि सन्ति इति भगवान् भाष्यकारः प्रतिपादयति। कानि च तानि वर्तन्ते, ते सुराः दुष्टः शब्दः यदधीतं यस्तु प्रयुङ्क्ते अविद्वांसः विभक्तिं कुर्वन्ति यो वा इमां चत्वारि उतत्वः सक्तुमिव सारस्वतीं दशम्यां पुत्रस्य सुदेवो असि वरुणः। अत्र इमानि यानि प्रयोजनानि अत्र दीयन्ते, तत्र वस्तुतः यथा रक्षादीनि कथितानि सन्ति, तेषां पृथक् पृथक्तया स्वरूपं भिन्न भिन्न रूपेण तेषां प्रयोजनता तत्र दृश्यते। एतेषां प्रयोजनानां प्रयोजनत्वं तत्र स्वरूपं दृष्ट्वा न निश्चेतुं शक्यते। ते असुरा इति दुष्टा शब्दाः। वस्तुतः एतानि कानिचित् वाक्यानि सन्ति, तेषां वाक्यानां प्रथमं पदम् अथवा पदसमूहं वा लघुरूपम् आदाय एतानि प्रयोजनानि अत्र दत्तानि सन्ति। तो तेन पदेन तत्र पदसमुदायेन वा व्याकरणाध्ययनस्य प्रयोजनत्वं प्रतिपाद्यते। अतएव एतेषाम् आनुषाङ्गिकत्व विषयेपि कैयटः कथयति, आनुषाङ्गिकत्वं चैषां वर्गद्वयोपादानम्। आनुषाङ्गिकत्वं मुख्य प्रयोजनानि तानि कस्तानि सन्ति। अत्र नागेशभट्टोऽपि कथयति यत् वक्ष्यमाण वाक्यानि प्रवर्तकानि तद्बोध्यानि फलानि इति विवेकः। अर्थात एतानि वाक्यानि सन्ति यानि प्रवर्तकानि सन्ति और तद्बोध्य फलानि प्रयोजनत्वेन वर्तन्ते इति भाष्यत्र नागेशभट्टः कथयति। प्रथमं प्रयोजनं वर्तते ते सुराः इति। एतस्य किं तात्पर्यम्? ते सुरा हेलयो हेलय इति कुर्वन्तः परा बभूवुः, तस्मात् ब्राह्मणेन न म्लेच्छित वै नापभाषित वै म्लेच्छो हवा एष यदपशब्दः म्लेच्छा मा भूम इत्यध्येयं व्याकरणम् इति। ते असुरा हेलयो हेलय इति कुर्वन्तः परा बभूवुः इति यद्वाक्यं वर्तते, तत्र एतद्वाक्यं तत्र कुत्रचित् श्रुतौ आगतं वर्तते। तदेव वाक्यम् अत्र भाष्यकारेण अत्र उपात्तम्। अर्थात् अत्र अनेन वाक्येन किं प्रतीयते? यद् अपशब्दस्य उच्चारणं न करणीयम्। अपशब्दस्य उच्चारणेन कथनेन दोषः भवति, स च दोषः स्मान् पतने तत्र प्रयोजयति इति एतस्य तात्पर्यमागच्छति। यतो ते असुरा हेलया हेलया इति कुर्वन्तः परा बभूवुः। अत्र अपभाषणं किमस्ति? रकारस्य लकारकरणम्। अरिशब्दस्य प्रथमा बहुवचने संबोधने हे अरयः इति रूपं भवति। हे अरयः, हे अरयः।
तो इति अत्र म्लेच्छितत्वं वर्तते रकारस्य स्थाने लकारकरणम् अपि च तत्र यद् द्वित्वादिकार्यं भवति तो द्वित्वादिकार्यमपि तत्र पदस्य द्वित्वं भवति पदसमुदायस्य द्वित्वं न भवति अत्र हे अरयः इति पदसमुदायस्य द्वित्वं वर्तते तो अत्र अपभाषणं म्लेच्छनं वा तत्र एवं रूपेण विहितम् केन रूपेण रकारस्य स्थाने लकारविधानं पदद्वित्व विषये तत्र पदसमुदायद्वित्वविधानम् एतदेव अपभाषणम् अतएव अत्र प्रदीपकारः कथयति अत्र पदद्विर्वचने कार्ये वाक्यद्विर्वचनं लत्वं च म्लेच्छनम् इति कथयति एवं तत्र म्लेच्छनं वर्तते अत्र अर्थवादः अपि भवति अर्थवादो नाम स्तुतिनिन्दापरकं वाक्यम् अर्थवादः तेन अत्र निन्दार्थवादेन अत्र न म्लेच्छित वै एतस्यैव तात्पर्यं नापभाषित वै इति कथितम् अतएव भाष्यकारः कथयति म्लेच्छो हवा य एष यदपशब्दः अर्थात म्लेच्छ शब्दस्य पर्यायः भवति अपशब्दः तो म्लेच्छा मा भूम अर्थात अपशब्द भाषिणः वयं न स्याम इति अध्येयं व्याकरणम् इति भाष्यकारः प्रतिपादयति अत्र म्लेच्छित वै इति शब्द म्लेच्छ म्लेच्छणे इति धातुः वर्तते कृत्यार्थे तवै इत्यादि सूत्रेण अत्र तवै प्रत्ययः यः तुमनार्थे भवति म्लेच्छ शब्दः सामान्य रूपेण तत्र यदा तत्र म्लेच्छ धातुः घय प्रत्यय कर्मणि घय प्रत्यय कृत्स्यते म्लेच्छ शब्दः निष्पद्यते हे अरयः इत्यादि तत्र हैहे प्रयोग हैहयोः इति सूत्रेण अत्र किं नामधेयं तत्र वस्तुतः अत्र प्लुतो भवति प्लुतानन्तरं तत्र प्रकृतिभावो भवति किन्तु अत्र प्रकृतिभावोऽपि न कृतः वर्तते एतदपि अपभाषणं वर्तते एवं एतस्मिन् विषये ये तत्र दोषाः दत्ताः सन्ति ते सर्वे दोषाः व्याकरणाध्ययनेन दूरीक्रियन्ते अतएव व्याकरणस्य अध्ययनम् आवश्यकं वर्तते वयं सर्वे तत्र साधुशब्दानामेव प्रयोगं कुर्मः असाधुशब्दानां प्रयोगः अस्माकं भाषणे न भवेत् एतदर्थं व्याकरणस्य अध्ययनम् अस्माकं समेषामपि तत्र कृते आवश्यकं वर्तते इति सूचयति अनेन भाष्यकारः इत्थम् अयं विचारः अत्र समागतः अग्रे तत्र विचारः वर्तते दुष्टः शब्दः इति दुष्टः शब्दः स्वरतो वर्णतो वा मिथ्या प्रयुक्तो नतमर्थमाह सवाग्वज्रो यजमानं हिनस्ति यथेन्द्र शत्रु स्वरतोपराधात् इदं पद्यं बहुत्र समागतं निरुक्तेऽपि आगतं वर्तते महाभाष्ये तु अस्त्येव किञ्चित् भिन्नतया पाणिनीयशिक्षायामपि वर्तते दुष्टः शब्दः नाम अपशब्दः अपशब्दस्य प्रयोगः न करणीयः अपशब्दत्वं कथम् आगच्छति शब्देषु तर्हि स्वरतः वर्णतः स्वरेण तत्र अपशब्दो भवति वर्णतः भवति तर्हि किं जायते मिथ्या प्रयुक्तः अर्थात यदा
तत्र सदुष्टः मिथ्याप्रयुक्तानां सदुष्टः प्रयुक्तः भवति चेत् स तम अर्थम अभिलषितम अर्थम अभीष्टम अर्थम न आह न कथयति। अथ च किं भवति स वाग्वज्रः यजमानं हीनस्ति, अर्थात यदा याज्ञिक प्रयोगे तस्यैव अपशब्दस्य प्रयोगः क्रियते चेत् सः येन तत्र अभीष्ट बोध विषये प्रयोगेण तस्य ज्ञानं विधातुं कश्चन वाञ्छति तम अर्थम न लभते, अर्थात तद् भिन्नम अर्थम एव बोधयति। यदा तत्र प्रयोगः भवति तत्र सकल शकल, तो सकल शब्दः संपूर्णस्य बोधकः भवति, शकल शब्दः तत्र खण्डस्य बोधकः भवति। एवं तत्र वर्णदोषस्य विषये स्वरदेश विषये अत्र भाष्यकारः कथयति यथेन्द्र शत्रु स्वरतो पराधात्, यथा इंद्र शत्रु शब्दः स्वरतः अपराधात् अर्थात् स्वरस्य दुष्ट प्रयोगेण यजमानं हीनस्ति, यजमानस्य तत्र नाशं विदधाति। अयं तत्र कश्चन कथानक विशेषः वर्तते यत् यदा तत्र विश्वरूपं हतवान् इन्द्रः तदा तस्य इन्द्रस्य विनाशाय त्वष्टा एकं यागं कृतवान्। तस्मिन् यागे यः मन्त्रः ऊहितः तत्र इन्द्रशत्रुः वर्धस्व इति तत्र मन्त्रप्रयोगः कृतः। इन्द्रशत्रु इत्यत्र शत्रु शब्दः शातयिता घातकः एवं रूपेण तत्र प्रसिद्धः वर्तते। अत्र इन्द्रस्य शत्रुः वर्धस्व इति तात्पर्यार्थे तत्र इन्द्रशत्रुर्वर्धस्व इति प्रयोगः करणीयः स्यात्। किन्तु अत्र याज्ञिकैः इन्द्रः शत्रुः यस्य अर्थात इन्द्रः एव यस्य घातकः भवतु एवं रूपेण इंद्रशत्रु शब्दः तत्र प्रयुक्तः। तो कथम इंद्रशत्रु शब्दः इंद्रस्य शत्रुः अर्थात इंद्रस्य घातकः वर्धस्व इत्यर्थे न प्रयुक्तः भवति। इंद्रः शत्रुः अर्थात इंद्रः एव शत्रुः घातकः यस्य भवतु स एव वर्धस्व एवं रूपेण कथम जातः स्वरतोपराधः। तात्पर्यम् इदमस्ति यथा पूर्वं स्थूल प्रशति मरड्वाहिम आलभेत इत्यादि विषय उक्तम आसीत् स एव विषय अत्रापि आगच्छति। अत्र इंद्रस्य शत्रुः इति अर्थः तदेव भवितुमर्हति इंद्रशत्रु शब्दस्य। यदा इंद्रशत्रु शब्दः अन्तोदात्तः प्रयुक्तः स्यात् अर्थात इंद्रशत्रु इत्यत्र तृ घटकः इकारः उदात्तः प्रयुक्तः स्यात्। किन्तु अत्र किं जातम् अत्र याज्ञिकैः इन्द्रशत्रुते इन्द्रघटकः यः द्रकार घटकः अकारः सः उदात्तः कृतः वर्तते। अतः अत्र पूर्वपद प्रकृतिस्वरः सञ्जातः। तेन एतस्य अर्थः भवति इन्द्रः इन्द्र एव शत्रुः घातकः शातयिता घातकः यस्य सः वर्धस्व अर्थात यह इंद्रः एव अन्यः कश्चन एतस्य घातकः न भवेत् इंद्रः एव एतस्य घातकः स्यात् एवं भूतः अयं यजमानः वर्धस्व। अनेन किं जातम् अनेन यः तत्र यागेन यः जनः उत्पन्नः वृत्रासुराख्यः सः यद्यपि सर्वान् देवान् जितवान् न हि कश्चिन् अन्यः तस्य समक्षं तत्र युद्धाय सम्यक्तया समर्थः अभवत्, किन्तु सः इन्द्रेण घातितः।
एवमेव तत्र स्वरस्य तत्र दुष्टप्रयोगेण अर्थस्य अनर्थः संजातः। तो एवं रूपः अनर्थः न भवेत्, सः शब्दः यस्मिन् अर्थे प्रयोगाय या वो अर्थबोधनाय कृतः वर्तते स एव अर्थः तत्र गृहीतः भवेत् इति कृत्वा तत्र स्वरस्य ज्ञानम् आवश्यकम्। स्वरज्ञानं व्याकरणं विना न सम्भवम्। तस्मात् हेतोः व्याकरणस्य अध्ययनं करणीयम् इति एतस्य तात्पर्यम्। अतएव सः वाग्वज्रः भवति। सः शब्दः कः शब्दः? अशुद्धः प्रयुक्तः शब्दः। तदेव वाग्वज्रः, वागेव वज्रः इति वाग्वज्रः। वाणी रूपः वज्रः इत्यर्थः। अतएव तत्र वृत्तासुरस्य घातकः स्वयं इन्द्रः एव संजातः। एवं रूपेण अत्र स्वरस्य तत्र दुष्टप्रयोगेण अयम् इन्द्रशत्रुः शब्दः एव तत्र दुष्टः भवति। तस्य दुष्टत्वस्य सत्त्वात् अत्र यः यजमानस्य मुख्यं प्रयोजनं सः न सिद्ध्यति। अस्मात् हेतोः अत्र व्याकरणस्य अध्ययनम् आवश्यकं वर्तते इति प्रतिपादितं भगवता भाष्यकारेण। अग्रे वर्तते यदधीतम् इति। यदधीतम् अविज्ञातं निगदेनैव शब्दते, अनग्नाविव शुष्कैधो न तज्ज्वलति करिचित्। एतस्य मुख्यं प्रतिपाद्यं किमस्ति? अर्थात ये शब्दाः अस्माभिः अधीताः भवन्ति तेषां समेषां शब्दानाम् अर्थज्ञानमपि अस्मासु भवेत्। प्रायः वयं किं कुर्मः? अर्थः अस्माभिः ज्ञायते न वा ज्ञायते, तस्य कण्ठीकरणं कृत्वा केवलं शब्दज्ञानं सामान्यरूपेण कुर्मः। प्रायः वैदिकाः अन्ये अपि भूता जनाः ये स्तोत्रं पठन्ति, देवान् ध्यायन्ति स्तोत्रैः, किन्तु स्तोत्रस्य किं तात्पर्यं नैव जानन्ति। वेदज्ञाः ब्राह्मणाः अपि प्रायः वेदशब्दानाम् अर्थं नैव जानन्ति। तेषां कृते इदं प्रयोजनं दत्तं वर्तते समेषां यद् यत् यद् ये शब्दाः वैदिकशब्दाः वा लौकिकशब्दाः अस्माभिः अधीताः सन्ति तेषाम् अर्थज्ञानमपि अस्मासु अवश्यमेव भवेत्। अर्थज्ञानं कथं स्यात्? न व्याकरणाध्ययनेन एव भविष्यति। अतएव भगवान् भाष्यकारः कथयति यद् अधीतम् अविज्ञातम्। यद्यपि शब्दरूपस्य अनुपूर्वी रूपस्य तस्य शब्दस्य शास्त्रस्य वेदादीनाम् अस्माभिः अध्ययनं कृतम्, किन्तु तेषां यत् स्वरूपम् अस्माभिः अधीतं तत् पाठमात्रेण अधीतम्। अर्थात केवलं शब्दानामेव अध्ययनं कृतं। शब्दानां ये अर्थाः सन्ति तेषाम् अध्ययनम् अस्माभिः न कृतं। निगदेनैव शब्दते, निगदेनैव पाठमात्रेणैव शब्दते, अर्थात् शब्दरूपेण ज्ञानं क्रियते। तर्हि ते शब्दाः अधीताः लौकिकाः वा वैदिकाः वा ते कथं भूताः सन्ति अस्माकं कृते? अर्थप्रदायकाः न भवन्ति। यथा शुष्कमपि इन्धनम् अग्निं विना नैव दग्धुं शक्यते। शुष्कमपि इन्धनम् अग्निं विना नैव दग्धुं शक्यते। अनग्नाभिः शुष्कैधो न तज्ज्वलति कर्हिचित्। तथैव अर्थज्ञानं विना ये शब्दाः शास्त्रीयाः वैदिकाः लौकिकाः वा अस्माभिः अधीताः सन्ति तेषाम् अर्थज्ञानं विना तद्ज्ञानं निष्प्रयोजनमेव भवति। यतोहि यद्यपि जनाः कथयन्ति तत्र भवतूनां लौकिकं प्रयोजनं न भवेन्नाम, किन्तु पुण्यजनकत्वात् तेषाम् अदृष्टं प्रयोजनं तु सिद्ध्यत्येव। तत्र कारणं
वर्तते एका उक्तिः वर्तते तत्र संभवति दृष्टफलकत्वे अदृष्टफलस्य अन्यायत्वात् यदा दृष्टफलं भवितुमर्हति तदा अदृष्टफलस्य केवलं कल्पनम् अन्यायं भवति। तो दृष्टफलं किमस्ति शब्दानां ये शब्दाः अस्माभिः अधीताः लौकिका वैदिका वा तेषां ज्ञानम् अस्मासु स्यात्। तद् ज्ञानं कथं भवितुमर्हेत् व्याकरणेन। अतएव भाष्यकारः कथयति तस्मात् अनर्थकं मा अधिगीष्मै इति अध्येयं व्याकरणम्। अर्थात् अस्माकं शब्दानां यद् अध्ययनं वर्तते तेषां शब्दानाम् अनर्थकम् अर्थरहितम् अस्माकम् अध्ययनं न स्यात्। ये शब्दाः अस्माभिः अधीताः तेषाम् अर्थानामपि ज्ञानम् अस्मासु भवेन्नाम एतदर्थं व्याकरणस्य अध्ययनम् अस्माकं कृते आवश्यकं वर्तते। यतो हि अनर्थकं नाम्नि किम् अनर्थकानाम् अर्थरहितं नहीं अर्थकं निष्प्रयोजनं भवति। अनर्थकं निष्प्रयोजनम् अस्माकम् अध्ययनं न भवेत् इति कृत्वा व्याकरणस्य अध्ययनं करणीयं। यदा व्याकरणस्य वयम् अध्ययनं कुर्मः तदा तस्य शब्दस्य का प्रकृतिः कः प्रत्ययः कस्मिन् अर्थे प्रकृतिः वर्तते कस्मिन् अर्थे प्रत्ययः तस्मात् विधीयते एतत् सर्वस्य ज्ञानम् अस्माकं तत्र व्याकरणज्ञानेन भवति इति कृत्वा व्याकरणस्य अध्ययनम् आवश्यकं भवति। अग्रे वर्तते यस्तु प्रयुङ्क्ते। यस्तु प्रयुङ्क्ते इत्यस्य किं तात्पर्यम्? यस्तु प्रयुङ्क्ते कुशलो विशेषे शब्दान् यथावत् व्यवहारकाले सोऽनन्तमाप्नोति जयं परत्र वाग्योगविद् दुष्यति चापशब्दैः। अत्र इदं यत् पद्यं वर्तते तत्र यस्तु प्रयुङ्क्ते इति प्रतीकमादाय एतत् प्रयोजनं कथितं वर्तते। तो यः कुशलः विशेषे अर्थ विशेषे व्यवहार काले यथावत शब्दान् प्रयुङ्क्ते यथावत अर्थबोधं विधाय यम् अर्थं बोधयितुं तत्र शब्दः प्रयुङ्क्ते तम् एव अर्थं गृह्णाति तमेव अर्थं सः तत्र जानाति स्वकीयेन शब्दोच्चारणेन। अतः सः कुशलः शब्दप्रयोग कुशलः अर्थविशेषे व्यवहारकाले यदा यथावत् शब्दानां प्रयोगं विदधाति सः परत्र नाम तत्र स्वर्गादिलोके सह तत्र वाग्योगवित् सह वाग्योगवित् अर्थात वाणीनां प्रयोगयोगवित् परत्र स्वर्गादिलोके अनन्तं जयम् उत्कर्षं प्राप्नोति अपशब्दैश्च दुष्यति किन्तु अपशब्द प्रयोगेण दुष्यति दुष्टः भवति। अतएव तस्मिन् विषये कथितं वर्तते एकः शब्दः सुप्रयुक्तः स्वर्गे लोके च कामधुक् भवति। अर्थात एकस्यैव शब्दस्य यदा सम्यक्तया ज्ञानम् अस्मासु भवति तस्य प्रयोगज्ञानं भवति अर्थज्ञानं भवति तस्य स्वरूपज्ञानं भवति तस्य प्रयोगेण तत्र स्वर्गादि लोकस्यापि प्राप्तिः भवितुमर्हति इति एतत् तात्पर्यमादाय भगवता भाष्यकारेण अयं विषयः उपस्थापितः वर्तते। अत्र प्रश्नः भवति अपशब्दैः किं वाग्योगविद् एव दुष्यति कश्चन अन्यः वा दुष्यति। यतो हि भगवान् भाष्यकारः कथयति यः वाग्योगविद् व्यवहार काले विशेषे कुशलः तो शब्दान् यथावत् प्रयुङ्क्ते सः परत्र अनन्तं जयम् आप्नोति प्राप्नोति लभते अपशब्दैश्च दुष्यति अर्थात अपशब्द प्रयोगेण सह दुष्टः भवति। भाष्यकारः प्रश्नः करोति कः दुष्यति पुनः उत्तरं ददाति वाग्योगविदेव अर्थात वाण्याः प्रयोग विषयः सम्यक् जानाति किन्तु सम्यक्तया प्रयोगं न कृतवान्
एवं भूतः वाग्योगविद एव दुष्यति उत एतत् अर्थात कथम दुष्यति यो हि शब्दान जानाति अपशब्दान अपि असौ जानाति यथैव शब्द ज्ञाने धर्मः एवं अपशब्द ज्ञाने भी अधर्म। अर्थात यह शब्दान साधु शब्दान सम्यक जानाति तो अयम शब्दः साधु अयम शब्दः असाधु इत्यपि जानाति। यतोहि यदा शब्दान जानाति तदा तस्य इत्थमपि ज्ञानं भवति यत् एतत् यत् अयम अपशब्दः अयम शब्दः। तो यदा शब्दान जानाति अपशब्दान तो यथा शब्द ज्ञाने धर्मः भवति तथैव अपशब्द ज्ञाने अधर्मः अपि तस्य स्यात्। पुनः कथयन्ति भाष्यकाराः अथवा भूयान अधर्मः प्राप्नोति अधिकः अधर्मः भवति। कथम अधर्मः अधिकः अधर्मः भवति भूयांसः अपशब्दाः अल्पीयांसः शब्दाः। यतोहि अपशब्दाः अधिकाः भवन्ति शब्दाः अल्पाः भवन्ति। कथम यतोहि एकैकस्य शब्दस्य बहवः अपभ्रंशाः एकस्य शब्दस्य अनेके अपभ्रंश शब्दाः भवन्ति। उदाहरणं ददाति भाष्यकार यथा गौर इत्यर्थस्य गावी गोणी गोता गोपा तलिका एवं इत्यादयः अपभ्रंशाः। यथा गौः इति शब्दः वर्तते तस्यैव गौः इति शब्दस्यैव कृते कुत्रा गावी इति कथ्यते कुत्रापि गोणी इति कथ्यते कुत्रापि गोता इति कथ्यते कुत्रापि गोतलिका इति कथ्यते अन्यत्र गाय इति कथ्यते। एवं बहुषु स्थलेषु भाषाभेदात् तत्र अनेके शब्दाः एकस्य शब्दस्य अपभ्रंशाः वर्तन्ते। अपशब्दत्वे अपशब्दत्वं नाम किम् तो व्याकरण शास्त्रेण व्युत्पत्तिरहितत्वमेव अपशब्दत्वम्। तो येषां व्युत्पत्तिः व्याकरण शास्त्रेण न भवितुमर्हति अथवा शिष्टात् प्रयुक्तत्वं च वर्तते अर्थात् शिष्टैः येषां प्रयोगः न क्रियते। एवं भूताः शब्दाः अपशब्दाः कथ्यन्ते ते बहवः भवन्ति अतएव शब्दज्ञाने धर्मः अपशब्दज्ञाने अधर्मः इति कथनं वर्तते। अत्र पुनः प्रश्नः भवति यः अवागयोगविद् वर्तते तस्य किं स्यात् किं तस्य दोषः भवति न वा भवति। अर्थात एवं भूतः कश्चन जनः वर्तते यः किमपि अध्ययनं न कृतवान् व्याकरणस्यापि अध्ययनं न कृतवान् तो सः तु वाण्याः तत्र व्युत्पत्त्यादि स्वरूपं नैव जानाति तो सः अवागयोगविद् वर्तते चेत् सः तत्र अपशब्दानां प्रयोगं विदधाति तर्हि तस्य धर्मः भविष्यति वा अथवा अधर्मः भविष्यति इति प्रश्नः भवति। तो पूर्वपक्षतया भगवान् भाष्यकारः कथयति अज्ञानं तस्य शरणम् अर्थात् स जानात्येव नहीं यद् अयम् अपशब्दः वा शब्दो वा वर्तते तो तर्हि यदा न जानाति केवलं सामान्य रूपेण प्रयोगं विदधाति तस्य न तु धर्मः भवति न च अधर्मः भवति। एवं रूपेण तत्र अज्ञानं तत्शरणम् एतस्य तात्पर्यं भवति। भाष्यकारः कथयति यत् एतत् उचितं नास्ति विषमः उपन्यासः न अत्यन्ताय अज्ञानं शरणं भवितुमर्हति। भवतु नाम कुत्रापि अज्ञानं रक्षकं स्यात् किंतु सर्वत्रैव अज्ञानं रक्षकं भवतः भवति इति न समीचीनम्। कथम् उदाहरणत्वेन ददाति यो हि अजानन् वै ब्राह्मणं मन्यात् सुरं वापि वेद सोऽपि मन्ये पतितः स्यात्। यथा कश्चन तत्र हतवान् सः ब्राह्मणः आसीत् किंतु सः इत्थं
न ज्ञातवान् यत् अयं ब्राह्मणो वा अब्राह्मणो वा, किन्तु यदा हतवान् तदा ज्ञातवान् अयं ब्राह्मणः, अथवा नैव तदापि न ज्ञातवान्, तदापि ब्रह्महत्याजन्यः यः दोषः स तस्मिन् भवत्येव। एवं यः न जाननपि तत्र सुरां पिबति तदापि सः दुष्टः भवति, सुरापायी कथ्यते। एवं रूपेण यः शब्दान् जानाति न वा जानाति, अपशब्दान् जानाति अपशब्दान् प्रयुङ्क्ते चेत् तर्हि सोऽपि तत्र दुष्टः भवति। अनेन भाष्यकारः प्रतिपादयति। एवं तर्हि सोऽनन्तमाप्नोति जयं परत्र वाग्योग मुख्यं स्वरूपं किं स्यात् इति प्रश्नः भवति। तदा भाष्यकारः प्रतिपादयति पुनः, अत्र यः वाग्योगवित् सम्यक्तया शब्दं प्रयुङ्क्ते सः स्वर्गादिलोकेषु अनन्तम् उत्कर्षं प्राप्नोति, किन्तु यः अवाग्योगवित् सः अपशब्दैः दुष्यति। अतएव कः अवाग्योगविदेव, अथ यो वाग्योगवित् विज्ञानं तस्य शरणं, किन्तु यः वाण्याः प्रयोग विषयं सम्यक् जानाति तस्य दोषः केवलम् अपशब्दज्ञानेन अनुभवति। तस्य विज्ञानम् अर्थात् शब्दानां यत् ज्ञानं वर्तते तद् ज्ञानं तस्य संरक्षकं स्यात्, तस्य दोषः न स्यात् इति तात्पर्यम्। तत्र प्रश्नः भवति, को इत्थं पठितं यत् तत्र विज्ञानं तस्य शरणं भवति इति रूपेण। कुत्र एवं भूतः प्रयोगः वर्तते तदा उच्यते भ्राजानां श्लोकाः। भ्राजानां श्लोकाः के कथ्यन्ते? अत्र कात्यायन प्रणीताः श्लोकाः एव भ्राजा श्लोकाः भवन्ति इति उद्योतकारेण तत्र समाहितम्। प्रश्नः भवति, किञ्च भो श्लोकाः प्रमाणम्? किं श्लोकाः अपि प्रमाणत्वेन भवितुमर्हन्ति? अनेन ज्ञायते सर्वे श्लोकाः प्रमाणत्वेन स्वीकृताः न भवन्ति इति प्रतीयते। किन्तु भाष्यकारः किञ्चादा अवश्यमेव प्रमाणं भवति। यदि प्रमाणं श्लोकाः प्रमाणं भवितुमर्हन्ति चेत् तर्हि अयमपि प्रमाणं भवितुमर्हति, अर्थात् अयं श्लोकः प्रमाणं भवितुमर्हति। यदुदुम्बरवर्णानां घटीनां मण्डलं महत्, पीतं न गमयेत् स्वर्गं किं तत्कृतुगतं नयेत्। तत्र पूर्वपक्षस्य कस्यचित् उक्तिः वर्तते, यतोहि तत्र सोमादियागे सोमरसस्य पानं भवति, क्रियते। सोमरसस्य निर्माण विषये भी काचित् एवं भूता प्रक्रिया या तत्र सुरा निर्माण तुल्या वर्तते। तत् स्वरूपम् आदाय निन्दार्थम् अयं श्लोकः प्रयुक्तः वर्तते। यदा उदुम्बरवर्णानां रक्तवर्णानां घटीनां बृहद्घटीनां मण्डलं समूहं यः पीबति तदापि सः स्वर्गं नैव गच्छति चेत् तर्हि केवलं प्रसादरूपेण यज्ञगतं यत् सुरापानं वर्तते तेन तस्य स्वर्गगमनं भवितुमर्हति। अर्थात् तत्र मात्रापि सुरामात्रापि यत्र अल्पीयसी वर्तते, यदा तत्र भूयसी तत्र या मात्रा तस्याः पानेन चेत् स्वर्गस्य प्राप्तिर्न भवति। किम अल्पीसी या मात्रा स्वर्गगतस्य तत्र यज्ञगतस्य सुरापानस्य वर्तते सोमपानस्य, किं तेन स्वर्गमनं कथं भवितुमर्हति इति कस्यचित् प्रमत्तस्य प्रश्नः। तदा भगवान् भाष्यकारः समादधाति, प्रमत्त गीत एव तत्र भवतः। अर्थात् अयं यः श्लोकः सः केनापि शिष्टेन प्रयुक्तः नास्ति। प्रमत्तः अशिष्टः। अशिष्टः नाम
यह विचारम विनैव शब्दान प्रयुंक्ते सह अशिष्टः यह सम्यक्तया विचारम विधाय शब्दान प्रयुंक्ते सह शिष्टः अतएव अत्र लिखितम वर्तते यस्तु अप्रमत्त गीतम तत्प्रमाणम। तो यस्तु अप्रमत्त गीतः तत्प्रमाणम, अर्थात यह विचारम सर्वथा विचारम विधाय विद्वद्भिः सह तस्य परामर्शम विधाय यह सम्यक्तया विज्ञाय शब्दान् प्रयुङ्क्ते तस्यैव शब्दस्य प्रामाणत्वं भवितुमर्हति, अन्यस्य न भवितुमर्हति। तो यस्तु प्रयुङ्क्ते इत्यस्य तात्पर्यम् आयाति यह सम्यक्तया व्याकरणस्य अध्ययनं विधाय शब्द प्रयोग विषये तस्य शब्द प्रयोग विषय यत् प्रामाण्यं तत् प्रामाण्यम् अधिगम्य यदा सम्यक्तया विज्ञाय शब्दान् प्रयुक्ते तस्यैव प्रयुक्ताः शब्दाः प्रमाणत्वेन स्वीक्रियन्ते, अन्येषां शब्दाः प्रमाणत्वेन न स्वीक्रियन्ते। फलतः अत्र भगवता भाष्यकारेण अत्र प्रतिपादितं यत् व्याकरण ज्ञानं विना सम्यक्तया शब्द प्रयोगाणाम् अपि सामर्थ्यं न भवितुमर्हति इति कृत्वा व्याकरणस्य अध्ययनं सर्वेषां कृतम् आवश्यकं। यतोहि समयः सञ्जातः, अतः अत्रैव विरम्यते। सर्वेषां तत्र अभिनन्दनं। जयतु संस्कृतं, जयतु भारतम्।